ओम श्री गुरुभ्यो नमः। हरि ओम। शुक्लांबरधरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्मा तस्मै श्री गुरुवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। ध्यानं पीतांबरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधा सहायमतिसुन्दरमन्दहासं वातालयेशमविशं हृदि भावयामि। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमं स्कन्दं प्रथमदशकं भगवन्महिमानुवर्णनं सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्म तत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्त भाग्यञ्जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलभ्ये यदन्यत् तन्वा वाचादिया वा भजति बत जनः शुद्रतैव स्फुटेयम्। एते तावद्भयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निश्चेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्वै यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्तेव पुरिति बहुशः श्रूयते व्यासवाक्यम् तत्स्वश्चद्वाद्यदच्छादितपरमसुखश्चिद्गर्भनिर्भासरूपम् तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलि सुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्त्वदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यं तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पाधिकाले तस्यासु शुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि स्वमहिम विभवा कुण्ठवैकुण्ठरूपम् तत्ते प्रद्याग्रधाराधरललितकला यावलीकेलिकारं लावण्यसैकसारं सुकृतिजनदुषां पूर्णपुण्यावतारम् लक्ष्मी निश्चङ्कलीला निलयनममृतः सन्दसन्दोहमन्तः सिञ्चत्सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथा कष्टाते सृष्टिचेष्टा बहुतर भवकेधावः जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मध्याभिजाने नो चेजिह्वान् कथौ वा मधुतरमिदं तद्वपुश्चिद्रसान्द्रं नेत्रैश्चोत्रैकपीत्वा परमरससुधां बोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानां
अभ्यर्थान् कामान् अजस्रं वितरति परमा नन्दसान्द्राङ्गतिं च इत्थं निःशेषलभ्यो निरवधि फलः पारिजातो हरे त्वं क्षुद्रं तं चक्रवाटिं द्रुममभिलषति व्यर्थमर्तिव्रजोऽयं कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्तौ विशेषात् ऐश्वर्याधीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वय्युश्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः त्वं चात्मा राम एव चतुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्कराद्रीश्वर विनिमयमनं विश्वतेजोहराणं तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहयेषोपगीतम् अंगासंगा सदा श्रीरखिल विदसिना क्वापि ते संगवार्ता तद्वागा तद्वातागारवासिन् पुरहर भगवश्चब्दमुख्या श्रयोऽसि इति भगवन्महिमानुवर्णनं नाम प्रथमदशकं समाप्तम्। अत द्वितीयदशकं भगवद्रूपवर्णनम्। सूर्यस्पर्धि किरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमार्द्रहसितोल्लासं सुनासापुटं गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलकौस्तुभं त्वद्रूपौवनमाल्यहारपटला श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहा रत्नांगुलीयांकित श्रीमद्बाहुचतुष्क संगत गदा शंकारि पंकेरुहां कांचित कांचन कांचिलांचितलसत् पीतांबरालंबिनीं आलंबे विमलांबुजद्युतिपदां मूर्तिं तवार्तिच्चिदं यत् त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिदानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तद्रुग्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याभत कष्टमच्युत विभो त्वद्रूपमानोज्ञक प्रेमस्थैर्यमयाद चापलबला चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीय करुतैर्वेयं परश्वे स्थिरे तस्मिन्यन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये तद्ध्यान गुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्ताव दत्तादरा एवं भूतमनोज्ञतान वसुधा निष्कन्द संदोहनं त्वद्रूपं परिचिद्रसायनमयं चेतोहरं शृण्वतां सद्य प्रेरयते मतिं मदयते रोमञ्चयत्यङ्गकं व्यासिं चत्यपि शीतबाष्पविसरैः आनन्दमूर्च्छोद्भवैः एवं भूतदया हि भक्त्यमिहितो योगस्य योगद्वयात् कर्मज्ञानमयात् वृषोत्तमतरो योगीश्वरै गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकाशात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभा निष्कामन्नियत स्वधर्मचरणं यत्कर्म योगाभिधं तद्दुर्रेत्य फलै यदौपनिषद् ज्ञानोपलभ्यं पुनः तत्त्वौ व्यक्ततया सुदर्गमतरं चित्तस्य तस्माद् विभो त्वत्प्रेमात्मक भक्तिरेव सततं स्वादीयसि श्रेयसी अत्यायासकराणि कर्मपटलान्यश्चर्य निर्यन्मलाः
बोधे भक्तिपते तवाप्यच्युता मायान्ति किं तावता किष्ट्वा तर्कपते परं तव ब्रह्माख्यमन्ये पुनः चित्ता धृत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतजरी निर्मग्नेन स्वयं सिद्ध्यन्ति विमलप्रबोध पदवी क्लेशात् क्लेश क्लेश तत्तन्मति सद्य सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पद प्रेम प्रौढिरसाद्रता द्रुततरं वातालयादीश्वरा इति भगवद्रूपवर्णनं नाम द्वितीय दशकं समाप्तम्। अथ तृतीय दशकं भक्तस्वरूपवर्णनम्। पठन्तु नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितां गदक्लिष्टं कष्टं तव चरण सेवा रसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरु दयां भवत्पादाम्बोजस्मरण रसिको नाम निवहाम् अहङ्गायङ्गायं कुहचन विहस्यामि विजने कृपा ते जातः चेत् किमिव नहि लभ्यं तनुभृतां मदीय क्लेशौघ प्रशमन दशा नाम कियती न के लोकेऽस्मिन् न निशमयि लोका विरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनि प्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्बोजस्मरण विरुजो नारदमुखाः चरन्ति शस्वैरं सतत परिनिर्भात परचित् सदानन्दद्वैत प्रसर परिमग्ना किमपरं भवद्भक्तिस्पीता भवतु मम सैव प्रशमयेत् अशेष क्लेशौघं खलु हृदि सन्देह गणिका न चेद्वासास्योक्तिस्तव च वचनं नैगमवचः भवेन्नित्या रत्या पुरुषवचन प्रायमखिलम् भगवद्भक्तिस्तावत्र मुखमधुरा तद्गुणरसात् किमप्यारूढा चेद अखिल परिताप प्रशमनी पुनश्चान्ते स्वान्ते विमल परिबोधोदयमिलम् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरं विधूया क्लेशान् मे कुरु चरणयुग्मं द्रुतरसं भवत्क्षेत्रा प्राप्तौ करमपि च ते पूजन विधौ भगवन्मूर्त्या लोके नयनमत ते पाद तुलसी परिग्राणे ग्राणं श्रवणमपि ते चारुचरिते प्रभूता दिव्यादि प्रसभचलिते मामक हृदि त्वदीयं तद्रूपं परमसुखचिद्रूपमुदीयात् उदं चन्द्रो मांशो गलित बहुहर्षाश्रुनिवहः यतस्विस्मार्यसं दुरुपशमपीडा परिभवान् मरुद्गेहाधीशत् त्वयि खलु परांशोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूत् वरद गदभारं प्रशमयन् भवद्भक्तोत्तं सं झटति कुरु मां कंसदमन किमुक्तैर्भूर्योभिस्तव हि करुणा यावदुदीयात् अहं तावद्देव प्रहित विवितार्थ प्रपलित प्रलपितः पुरक्लुप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्ति व्यक्तं नति नुति निषेवा विरशयम् इति भक्त स्वरूप वर्णनं नाम तृतीय दशकं समाप्तम् इति
प्रथमं दशकं समाप्तम्। अथ द्वितीयस्कन्धम्। चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च। कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमुष्टविधयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुयात्। ब्रह्मचर्य दृढतादिभिर्यमैः प्राप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि प्रहृत्यास्महे भवदुपासनोन्मुखाः अस्फुटेव पुषिति प्रयत्नतः धारयेम दिशना मुहुर्मुहुः तेन भक्तिरसमन्तराद्रताम् उद्वहेम भवदग्रिचिन्तकाः विस्फुटाय वयवभेदसुन्दरं त्वद्रपुःसुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतस्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरता हृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायका आश्रितः पुनरतः परिच्युतो आरभेमहि च धारणादिकम् इत्थमभ्यसन निर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सञ्चरेम शुकनारदादिवत् स्वत्समाधिविजयेतु यः पुनर्मक्षुमोक्षरसिकक्रमेण वा योगवश्च मनिलं षडाश्रयैरुन्नयत्यज सुषुमन्यया यच्चन्यैः लिङ्गदेहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलक्ष पक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोतमहरालये यदा शेषवक्त्रदहनोष्मणादृते ईयते भवतु पाश्रयस्तदा वेदसपदमतः पुरैव वा तत्र वा तव पदेऽथवा वसं प्राकृतप्रलययेति मुक्ततां स्वेच्छया खलु पुरापि मुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षिति पयोतमोहनिलब्जो महत् प्रकृति सप्तकावृत्तिः तत्तदात्मकतया विशंसुकी याति ते पदमनावृतौ विभो अर्चिरादिगतिमीदृशुव्रजं विश्रुतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनीष मनिलेश पाहि माम्। अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं नाम चतुर्थं दशकं समाप्तम्। अथ पंचमं दशकं विराट पुरुषोत्पत्ति व प्रकार वर्णनम् व्यक्ताव्यक्तमिदं च किञ्चिदभवत् प्राकृत प्रक्षये मायायं गुणसाम्य रुद्ध विकृतौ त्वय्यागतायल्लयम् नो मृत्युश्च तथा मृतं च समभुन्नो नान्न रात्रे स्थितिः तत्रैकस्त्वमशिष्यता किल परानन्द प्रकाशात्मना कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा
निर्लीनता माययुः तेषान्नैव वदन्त्य सत्त्वमयि भो शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसून सदृशां भूयो भवत्सम्भवः एवं च द्विपरार्धकालविगता वीक्षांसि शुश्रूषात्मिकां बिभ्राणि त्वयि चक्षुभे त्रिभुवनी भावाय माया स्वयं मायाथा खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदुदुक्तस्या सहायक्रियाम् माया सन्नीतो प्रविष्ट वपुषा साक्षीति गीतो भवाम् भेदैस्तां प्रतिबिम्बतो विविशिवाम् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजब्जोऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्वप्रधान स्वयं जीवेस्मिन् खलु निर्विकल्पमः मृत्युद्बोध निष्पादकः चक्रेस्मिन् सविकल्पबोधकमहं तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधता मासाद्य वैकारिकः भूयस्तैजसतामसाविति भवन्याद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाशस्विनः वौनिन्दाच्युत मित्रकान् विदुविधि श्रीरुद्रशारीरकान् भूमन्मानसमुद्धवृत्तिबिलश्चित्ताख्यवृत्तान्वितं तश्चान्तं करणविभो तव बलात् सत्त्वां च एवासृजत् जातस्तैजसतो दशेन्द्रियगणास्तत्तामसांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्योम ततः ससर्जित विभो स्पर्शं ततो मारुतं तस्माद्रूपमतो महोत च रसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनादाध्याद्यधर्मान्वितं भूतग्रामिममं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जातः पृथक् नोषे कुब्रुवनाण्ड निर्मिति विधौ देवैरमीभिस्तदा त्वं नानाविध सूक्तिभिर्नुत गुणा स्तन्त्वान्यमून्या विषं श्वेष्टा शक्तिमुदीर्यतानि घटयन् हैरण्यमण्डव्यदाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्बिन्दन्न कृताश्चतुर्दश जगद्रूपौ विराडव्ययम् साहस्रैकरपादमूर्धनिवहे निःशेष जीवात्मकः निर्बातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् इति विराट पुरुषोत्पत्ति व प्रकार वर्णनम नाम पंचमं दशकं समाप्तम्। अतः षष्ठं दशकं विराट देहस्य जगदात्मात्कर्व वर्णनम्। एवं चतुर्दश जगन्मयतां गतस्य पातालमीश तव पादलवौ वदन्ति पादोर्ध्वदेशमपि देवरसातलं ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्गे तलातलमतो सुतलं च जानु किं चोरुभागयुगलौ वितलातले द्वे शोणीतलं जगनमम्बरमङ्गनाभिः वक्षश्च चक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखश्च
जनन्तपस्तु फालं चिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्निन्द् निर्बद्धवपुषे भगवन् नमस्ते त्वद्ब्रह्म रन्ध्रपदमीश्वर विश्वकन्दश्चन्दांसि केशवगनास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्ष मोक्षः कर्णौ दिशोश्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन् धरोत्तरोष्टौ तारागणाश्च दशनाश्च मनश्च दंष्ट्रा माया विलासहसितं श्वसितं समीरः जिह्वा जलौ वचनमीश शकुन्त पंक्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्निः देवाबुजस्तनयुगं तव धर्मदेवः पृष्ठं त्वधर्म इह देव मनस्सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्षा कुक्षिसमुद्रनिवहा वसनं तु सन्ध्ये शेफः प्रजापतिरसौ वृषणश्च मित्रः श्रोणिस्थलं मृगगणः पदयोर्नकास्ते हस्तुष्ट्रसैन्दवमुखा गमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहु चारुरुयुग्मचरणन् करुणाम्बुदेते संसारचक्रमहि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाड्यस्सरित्समुदयस्तरवश्च रोम जीयादिदौ वपुर निर्विशनीयमीशा ईदृग्जगन्म यवपुस्तव कर्म भाजां कर्मावसान समये स्मरणीयमाहो तस्यांतरात्मवपुषे विमलात्मनेते वातालया दीप नमोस्तु निरुन्दिरोगा इति विराट देहस्य जगदात्मात्पर्ववर्णनं नाम षष्ठमं दशकं समाप्तम् अथ सप्तमं दशकं हिरण्यगर्भोत्पत्ति वैकुण्ठवर्णनं च एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि दातः स्वयं यं शंसन्ति हिरण्यगर्भमखिलत्यै लोक्यजीवात्मकं यो भूत्पीतरजो विकार विकसन्नानासि सृक्षारसः सोऽयौ विश्वविसर्गदत्तहृदयः सम्पश्चमानः स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत् त्वं जगतां पते तपतपेत्येवं त्येवौ हि वैहाहिसिं वाणीमेनमशिश्रवः श्रुतिसुखान् कुर्वंस्तपः प्रेरणां कोऽसौ मामवदत् पुमानिति जला पूर्णे जगन्मण्डले दिक्षु दीक्ष किमप्यनीक्षितवता वाक्यार्थमुत्पश्चता दिव्यौ वर्षसहस्रमात्ततपसा तेनात्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोध विमोह साध्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दजरी च यत्र परम ज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमणि श्यामावदातत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयः भक्तिप्राप्त तथा विदोन्नतपदा दिव्यन्ति दिव्या जनाः
ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नाना दिव्यवधू जनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनरुद्यगात्रलतया विद्योतिता शान्तरा तत्त्वादाम्बुजसौरभैककुतुका लक्ष्मी स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवं तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्याकल्पति प्राकृति श्रीवत्साङ्कितमातकौस्तुभमणिश्चायारुणङ्कारणं विश्वेशान्तवरूपमैक्षत विधिस्तत्ते विभो भातु मे कालाम्बोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुष्टुकरं स्रष्टुष्टुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संवृत संभ्रमः कमलभूस्त्वत्पादपातोरुहे हर्षावेशवशं वदो निपतितौ प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादया द्वैताद्वैत भवत्स्वरूप परमस्मित्याचष्टतं त्वां भजे आताम्रे चरणे विनम्रमतन् मततं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सद्गविधिर्बिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोश्च नितरां तश्चित्तगूढस्वयं सृष्टौ तं समुदैरयस्य भगवन्नुल्लासयोल्लागताम् इति हिरण्यगर्भोत्पत्तिवर्णनं हिरण्यगर्भोत्पत्तिवैकुण्ठवर्णनं नाम सप्तमं दशकं समाप्तम् अथ द्वितीयस्कन्धं समाप्तम् अथ तृतीयस्कन्धं प्रलयवर्णनं जगत्सृष्टिवप्रकारवर्णनं च एवं तावत् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे यादिमे लब्ध जन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युग सहस्रमित्तान्यहानि तावन्मित्ताश्चरजनिर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृश्यं पुनरहर्मुखं कृत्य तुल्यां सृष्टिर्करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मा कल्पजनुषां च परायुषां तु सुप्त प्रबोधन समास्ति सदापि सृष्टिः पंचाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासाम् दिनावसानीत सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समयुः तदेदमे कार्णवमास विश्वं तवैव वेशे फणिराजशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसानि प्रबोधयेत्यादिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवधाम्ना
चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्य शक्तिः प्रथम प्रबुद्धा प्राबोधय त्वां किल विश्वनाथा विबुध्य च त्वं जलगर्भशायीं विलोक्य लोकान् अखिलान् प्रलीनान् तेष्ट्रेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददाथ सृष्टिं ततस्त्वदीया दयिनाभिरन्ध्रात् उदञ्च चिन्तन् किञ्चन दिव्यपद्मं निलीन निःशेष पदार्थमाला संक्षेप रूपं मुकुलायमानं तदेदम्बोरु तदेतदम्बोरुह कुन्मलन्ते कलेवरात्तो यपते प्ररूढं बहिर्निरीतं परितस्फुरद्भिः स्पदामभिद्वां तमलं न्यकृन्तत् सपुल्लपत्रे नितरा विचित्रे तस्मिन् भवद्दीय धृते सरोजे सपद्मजन्मा विधिरा विरासीत् स्वयं प्रबुद्धाखिल वेदराशिः अस्मिन् परात्मन् ननुपादकल्पे त्वमित्तमुत्थापितपद्मयोनिः अनंत भूमा मम रोगराशिं निरुन्दिवातालयवास विष्णु इति प्रलय वर्णनम जगत्सृष्टि प्रकार वर्णनम नाम अष्टमं दशकं समाप्तम् अथ नवमं दशकं जगत्सृष्टि प्रकार वर्णनम स्थितस्त कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्त्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षण कुतूहलात् प्रतिदिशं विवृताननः चतुर्वदनतामगाद्विकसद्दृष्टदृष्ट्याम्बुजाम् महर्णावविगूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयं तव तनुन्तु नालोकयन् कयेष कमलोदरे महति निस्सायो यहं कुतस्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् दितिस्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं तु कलेबरं दृष्टवान् ततः सकलनालिकविवरमार्गगोमार्गयं प्रयस्य शतवत्सरन् किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रदीः समाधि बलमाददे भवदनुग्रहैकाग्रही शतेन परिवत्सरै दृढ समाधि बन्धो लसत् प्रबोध विशदीकृत सकलु पद्मिनी संभवः अदृष्ट चरम अद्भुतं तव हि रूपमन्तर्दृशा व्यचष्ट परितुष्ट दीर्भुजग भोग भागाश्रयं किरीटमकुटोल्लसत्कटकरा हारकेयूरयुं मणिस्फुरितमेखलं सुपरिवीतपीताम्बरं कलाय कुसुमप्रभं गलतलोलसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मनि दर्शितं श्रुतिप्रकरदर्शित प्रचुर वैभवे वैभव श्रीपते हरे जय जय प्रभो पदं मुपैषि दिष्ट्यादृशोः पुरुष्व धियमाशु मे भुवन निर्मितौ कर्मटाम् इति द्रुहिण वर्णित स्वगुणं वै मां पाहि माम् लभस्य भुवनत्रयीरचन दक्षतामक्षतां गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे भवत्व किल साधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमा दधा मुदित चेतसौ वेदसं शतं कृत तपास्ततः सकलु दिव्य संवत्सराम् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम्
उदीक्ष्य किल कंपितं पयसि पंकजौ वायुना भवद्बल विजृंभितः पवनपातसी पीतवाम तवैव कृपया पुनः सरसिजेन तेनैव सह प्रगल्प्य भुवनत्रयीं प्रववृते प्रजा निर्मितौ तथाविद कृपाभरो गुरु मुरुत्पुराधीश्वर गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मान् गुरुदयो गुरुदयोक्षितैरीक्षितैः इति जगत् सृष्टि प्रकार वर्णनम नाम नवमं दशकं समाप्तम् अथ दशमं दशकं सृष्टि भेद वर्णनम वैकुंठवर्धित बलोत भवत्प्रसादात् अम्भोजयो निरिसृजत् किल जीवदेहान् स्तास्नूनि भूरुहमयानि तथा तिरश्चाम् जातिर्मनुष्य निवहानपि देवभेदान् मिथ्याग्रहास्मि मतिराग विपोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थविद्वानधूनः तेने त्वदीय चरणस्मरणौ विशुद्ध्यै तावत् ससज्ज मनसा सनकं सनन्दं भूयः सनातन मुनिं च सनुत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृह्णवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्दतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च विरिञ्चे त्यादौ रुरोद किल तेन सरुद्रनामा एकादशावयतया च विभिन्न रूपं रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्य दत्त च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरन्तम् रुद्राभिसृष्ट भयदा कृतिरुद्र संगः सम्पूर्यमाण भुवनत्रय भीतचेताः मामा प्रजा सृज तपश्चर मंगलाये त्याचस्ततं कमलभूर्भवदीरितात्मा तस्यात सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरक्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठ दक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकान् विसृजन्नथ कर्दमञ्च वाणिविदाय विधिरङ्गज संकुलो भूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराण निवहानपि सर्वविद्याः कुर्वन् निजान गणाश्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससद्गवृद्धिम् अप्रान्तुवं तव पदाम्बुजमाश्रितो भूत् जानन्नुपायमत देहमजो विभज्य स्त्रीपुंसभावमभजन्मनुतग्वधूभ्यां ताभ्यां च मानुषकुलानि विविर्दयं स्वं गोविन्दमारुतपुरेश निरुन्दिरोगाम् अत सृष्टिभेदवर्णनं नाम दशमं दशकं समाप्तम् अत एकादशं दशकं सनकादीनां वैकुंठ प्रवेश वर्णनं जय विजय शाप वर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्ति वर्णनं क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेशा मनोज्ञनैश्रेयसकाननादैः अनेकवापी मणिमन्दिरैश्च अनोपपन्तं भवतो निकेतं मुनीश्वरा प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनौ विवीक्षून् द्वास्तौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते मदमापकोपः
सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकाञ्चित प्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तां तदेददाब्जाय भवान् प्राप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयं स्थान विराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रा अनन्यनाथावतपार्षदौ तौ संरम्भ योगेन भवस्त्रिभिर्माम् उपेतमित्यात्तकृपन्यगादीः तदीयभृत्यावत कश्च पात्तौ सुरारिवीरा उदितौ द्वौ संध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवन्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं रुषान्युरुन्धा निजवासनान्धौ तयो हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्ज चचार गर्वाद्विनदन् गदावां ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेशयस्त्वां भक्तैकदृश्यः सकृपानिधे त्वं निरुन्दिरोगान् मरुदालयेश इति सनकादीनां वैकुंठ प्रवेश वर्णनम जय विजय शाप वर्णनम हिरण्यकशिपु हिरण्याक्षोत्पत्ति वर्णनम चेति एकदशं दशकं समाप्तम्। अथ द्वादशं दशकं वराहावतार वर्णनम भूम्युद्धरण वर्णनम च स्वायंभुवो मनुरतो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमाप शरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगौ व्यचिन्तेत् हा हा विभो जलमहं न्यपिभं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्तन्त्वदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटात् समभवौ शिशुकोलरूपी अङ्गुष्टमात्रवपुरुत्पतितौ पुरस्तात् भूयोत कुम्भिसदृशः समुद्रं बस्तास्त्वम् अभ्रेतताविदमुदीक्ष्य भवन्तमुच्चैः विस्मेरतौ विधिरगात् सह सूनुभिस्वैः कोऽसावचिन्त्य महिमा कितिरुद्दितो मे नासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धातरिशैलमात्रः सद्यो भवन् किल जगर्जित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यास्थिता च मुनयो नुनुहुर्भवन्तं तत्स्तोत्रहर्षुलमनः परिणद्य भूयः तोयाशयौ विपुलपूर्तिरवातरस्त्वम् ऊर्ध्वा प्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाग्मुखघोरघोणः तूर्णा प्रदीर्ण जलदः परिघूर्ण दक्षिणा स्तोत्रं मुनीन् शिशिरयन्नवतेरि तत्त्वम् अन्तर्जलन्तदनु संकुलनक्रचक्रं भ्राम्यतिमिङ्गिलकुलङ्कुल कलुषोर्मिमालाम् आविश्य भीषणरवेण रसातलस्तान् आकम्पयन् वसुमती मगवेशयस्त्वम्
दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशितां झटति कूटकिटिर्विभो त्वम् आपातुकान विगणय्य सुरारिकेठान् द्रंष्ट्राकुरेण वसुधा मदधा सलीलम् अभ्युद्धरन्नतधरान् दशनाग्रलग्नं मुस्ताङ्कुराङ्कितैवादिकपीवरात्मा उद्धूत घोर रस रसलीलाज्जलदेरुधञ्चं क्रीडावराहवपुरीश्वर पाहि रोगा इति वराहवतार वर्णनं भूम्युद्धरण वर्णनं चेति द्वादशं दशकं समाप्तम्। अथ त्रयोदशं दशकं हिरण्याक्षवधवर्णनं हिरण्याक्षं तावद्वरद भवदन्वेषण परं चरन्तं सांवर्ते पयसि निजजङ्गा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारद मुनिः शनैरुचे नन्दन् धनुजमपि निन्दं स्तव बलं समायावी विष्णुर्हरति भवदीयौ वसुमतीं प्रभो कष्टं कष्टं किमिदमपि तेनाभिगदितः न दन्क्वासौ क्वासाविति समुनिना दर्शितपथाः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तौ दितिसुतमवज्ञाय भगवन् महीन्द्रुष्ट्वा द्रंष्ट्रा चिरसि जगितां स्वेन महसा पयोधावादाय प्रसभमुदयुङ्क्ता मृदविदौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडं घटघटरवो दृष्टवियता रणालोकसुख्यान् मिलति रससङ्गादृतममुं निरुन्ध्या सञ्जातः प्रथममिति जात्रा जगदिशे गदोन्मध्ये तस्मिंस्तव खलु गदायन्दिति भुवः गदाघाताद् भूमौ झटिति पतिताया महभोः मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि दधानोरुचिषे ततश्चूलं कालप्रतिमरुषि दैत्ये विसृजति त्वयिं चन्दन्त्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदं स्वां समतनोत् गलन्माये मायस्त्वयि किल जगन्मोहनकरीः भवश्चक्रद्दो ज्योतिष्कणलवनिपातेन विदुते ततो माया चक्रे विततगणरोषां धमनसं गरिष्ठभिर्मुष्टिप्रहृतिभिरभिघ्नं तमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायस्सोऽयं तव चरणपाता प्रमथितः गलद्रक्तो वक्त्रादपतदृशिभिश्लाघितहतिः तदा त्वामुद्दाम प्रमदभरविद्योतिरुदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरवनुं वन्नध्वरतनुम् त्वचिच्चन्दारोमस्वपि कुशगणश्चक्षुचिघृतं चतुर्होतारोग्रौ सृगपि वदने चोदरैडा ग्रहा जिह्वायन्ते परपुरुष कर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुकरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्णन् सम्प्राप्य सुखरसविहारि मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम्।
अथ चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावता समनुस्मृततावकाङ्ग्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुकन्निनाय समये खलु तत्र कर्दमाख्याः द्रुहिणश्चाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवन् स्वामयुतं तमास्विषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लासिताननौ विभो त्वं वपुराविष्कुरुषे स्म कद्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां न वापि पुत्रिः कपिलं च सुतस्त्वमेव पश्चात् स्वगन्तिं चाप्यनुगृह्य निर्गतो भूः समनुश्चतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात् कर्दममागति प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्शन निवृतोऽपि तस्यां दृढ शुश्रूषणदया ददौ प्रसादम् सपुनस्त्वदुपासन प्रभावदयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपतेषु देवहूत्या शतवर्षं मतव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जनत्नो नुत्सुको न्यवात्सीत् निजभ्रतृङ्गिरभवन्निषेवा निरतायामत देवहूत्यां कपिलस्त्वमजायता जनानां प्रतयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशं जननै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम्। अथ पंचदशं दशकं कपिलोपदेशम् मतिरिह गुणसक्त्या बन्धकृत्यैश्च सक्ता त्वमृत कृदुपरुन्दे भक्तियोगस्तु शक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरुति त्वं देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मातृश्च भूता न्यपिरुदपि दशाक्षी पुरुषौ पञ्चविंशः इति विदित विभागो मुच्युते सौ प्रकृत्या कपिलतनुरुति त्वं देवहूत्यै न्यगादीः प्रकृतिगत गुणौघैर्नार्जते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरुति त्वं देवहूत्यै न्यगादीः विमलमतिरुपात्यैरासनाढ्यैर्मुदङ्गं मदङ्गं गरुडसमधिरूढौ दिव्यभूषायुधाङ्कं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरुति त्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः महिसुरसरिदोगप्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरुति त्वं देवहूत्यै न्यगादीः अहह बहुलहिंसां सञ्चितार्थैः कुटुम्बं
प्रतिदिनमनुपुष्णं स्त्रीजितो बाललाली विशति हि गृहसक्तो यातनामय्य भक्तः कपिलतनुरुतित्वं देवहूत्यै न्यगादीः युवति जठर खिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोर्धः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरुतित्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणोध्वोपगामी महिनिहितमकामं कर्म तूदात् पतार्थं कपिलतनुरुतित्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्गैः विमलमतिरतासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदिश्याम् परम किमु बहुत्या त्वद्वदाम्बोज भक्तिं सकल भय विनेत्रिं सर्वकामोपनेत्रिं वदसि खलु दृढं त्वं त्वद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपादस्त्व भक्तिम् इति कपिलोपदेशं नाम पंचदशं दशकं समाप्तम् अथ चतुर्थं स्कंदं षोडशं दशकं नरनारायणावतार वर्णनं दक्षयाग वर्णनं दक्षो विरिञ्चन तयोतमनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वदां च स्वाहां सविर्भुजि सतीं गिरिशेन त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसकं महितानुभावं यज्जन्मननि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुरुरुसुरौघाः दैत्यं सहस्रकवचं कवचैः परीतं सहस्रवत्सरतपस्समराभिलव्यैः पर्याय निर्मित तपस्समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोत ते शमतपो बलनिस्सहात्मा दिव्यांगना परिवृतं ब्रजि घायमायं कामो वसन्तमलया नीलबन्धुशाली कान्ता कटाक्ष विशिखैर्विकसद्विलास्यैः विद्यन्मुहुर्मुहुर कंपमुदीक्ष्य च त्वां भीतस्त्वयात जगदे मृदुहासभाजा भीत्यालमङ्गजवसन्त सुराङ्गनावः मन्मानसन्त्विहजुषध्वमिति ब्रुवाणः त्वं विस्मयेन परितव स्तुवतामतैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलै किल मोहमापुः दत्तां त्वया च जुगृहुस्त्रपयैव सर्वस्वर्वासि गर्व शमनीं पुनरुर्वशीं त्वां दृष्ट्वो वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनि भवन् महिमाववर्षा एवं प्रशान्तरमणीय तवरावतारा त्वत्तोदिको वरद कृष्ण तनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोन्दः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव शर्वं यज्ञेश वैरपिशुने स्वसुतां व्यमानी क्रुद्धेशमर्दितमकस्सतु कृत्तशीशः देवप्रसादितहराधतलब्धजीवः त्वत्पूरितक्रतुवरौ पुनरापशान्तिं
सत्वं प्रशान्तिकर पाहि मरुत्पुरेशा इति नरनारायणावतार वर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तम्। अत सप्तदशं दशकं ध्रुवचरितवर्णनम् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगतिः शरणं गताभूत्। अंके पितुः सुरुचिपुत्रकमुत्तमं सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवं किल सुनीतिसुतोदिरोक्ष्यम् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसंत्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्चे दूरं दुरुक्तिनिहतः सगतो निजाम्बां सापि स्वकर्मगति सन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंसा आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षा सन्दृष्ट नारद निवेदित मन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिसान्त्वित चित्तवृत्तौ बालस्त्वदर्पितमनाक्रमवर्धितेन निन्ये कठोर तपसा किल पञ्चमासां तावत् तपोबल निरुष्वति ते दिगन्ते देवार्तितस्त्वमुदयत् करुणार्द्रचेता त्वद्रूप चित्र सनिलीन मतिः पुरस्तात् आविर्बभूवित विभो गरुडाधिरूढः त्वद्दर्शन प्रमद भारत रंगितं तं ध्रुव्यां निमग्नमिव रूपरसायनेते तष्टूषमाणमवगम्य कपोलदेशे संसुष्टवानसिधरेण तथा दरेण तावद्विबोध विमलं प्रणुवन्तमेनम् आभाषतास्त्वमवगम्य तदीय भावं राजन् चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्युचिषे त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिल जनो नगरीमुपेतः रेमे चिरं भवदनुग्रह पूर्णकामः ताते गते च वनमाधृतराज्यभारः यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्न हृदया धनदादुपेतात् त्वद्भक्तिमेव सुदृढां ऋणोन्महात्मा अन्ते भवत्पुरुषनीत विमानयातः मात्रा समन्द्रुवपदे मुदितो यमास्ते एवं स्रभृत्य जनपालनलोदधिस्त्वं वातालयाधिपनिरुन्दिममायया गौन्। ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तम्। अत अष्टादशं दशकं ऋतुचरितवर्णनं जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अंगस्य व्यजनिसुतः सववेन नाम तद्दोष व्यतितमतिः स राजवर्यः त्वत्पादे नीतमना वनान् गतो भूत् पापोऽपि क्षितितलपालनाय वेनः पौराध्यैरुपनीतः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसं भूचक्रे तव यजनान्ययन्यरोत्सीत् सम्प्राप्ते हितकथनाय तापसौख्ये मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे
त्यक्तार्च्य त्यक्ताघे परिमदितदा दोतुरुण्डा परिमतिता दोरुदण्डात् दोर्दण्डे परिमतिते त्वमाविरासि विख्यातौ कृतिरिति तापसोपदिष्ट्यै सूतार्धै परिणुता भविभूरिवीर्यः वेनार्त्या कवलित संबधं दरित्री आक्रान्तान् निजधनुषा समामकार्षी भूयस्ता निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचिता चारुभाजनेषु अन्नादीन्याभिलषितानि यानि तानि स्वच्छन्दं सुरभितनो मधुदुहस्त्वम् आत्मानैयजति मकैस्त्वयि त्रिधामम् आरब्धे शततमवाजिमेधयागे स्पर्धालुश्च तमकयेत्य नीशवेशः कृत्वाश्वं तव तनयात् पराजितो भूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वौनं तं मुनिवरमण्डले जुहुषौ रुन्दानि कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमयि क्षतास्त्वयं त्वम् तद्दत्त्वौ वरमपुलभ्य भक्तिमेकां गंगा ते वीतपदः कदापि देवा सत्रस्तं मुनिनिवहं हितानि शंसम् ऐक्षिष्टा सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदित ददानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमया वातगेहवासिम् इति ऋतुचरितवर्णनं नाम 18 दशकं समाप्तम्। अथ 19 दशकं प्राचेतसकथानुवर्णनम्। ऋतोस्तु नप्ता ऋतुधर्मकर्मटः प्राचीनभर्गयुवतौ शतधृतौ प्रचेतसो नाम सुचेतसौ सुताम् अजीजनत्तत्करुणां पुराणि वा पितुशुश्रूषा निरतस्य शासनां भवत्तपस्याभिरता दशापिते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरं तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशत् भक्ततमस्त्ववस्तवं स्तवन् जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतां समाः भवत्सुखास्वादरसादमीश्वियान् बभूव कालो ध्रुववन्न शीघ्रताम् तपोवीरेशामतिमात्रवर्धिभिः सयन्यहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारदौ प्रदर्शितात्मा भवदात्मा तां ययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदंशितद्युतिः प्रचेतसां तावदया च तामपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिना भवत्यवसौ रुद्रनुतिश्च कामदा अवाप्य कान्तां तनयां महीरुहां तया रमन्वन् दशलक्षवत्सरीं सुतोस्तु दक्षो ननु तत्क्षणाश्च मां प्रयास्यते त्यन्यगदो मुदैवताम् ततश्च ते भूतलरोदिनस्तरून् हृदादहन्तो दुहिनेन वारिताः द्रुमैश्च दत्तान् तनयामवाप्यताम् त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताद्वराः
प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविदा त्वमीशवातालयवा पाहि माम्। अथ प्रचेतसा कथानुवर्णनं नाम एकोनविंशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। अथ विंशतितमं दशकं पंचमं स्कंदं वृषभयोगीश्वरचरितवर्णनं प्रियव्रतस्य प्रियपुत्रभूतात् आग्नीन्द्रराजदुरितो हिनाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्टै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्त्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बहिर्षि विश्वमूर्ते नाभिप्रियाय मतमेरुदेव्यां त्वमंशतो भूरुषभाभिधानः अलोक सामान्य गुण प्रभाव प्रभाविता शेष जन प्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिस्सह मेरुदेव्यां तपोवनं प्राप्य भवन्निषेवि गतः किलानन्दपदं पदं ते इन्द्रस्त्वदुष्कर्ष कृतादमश्चात्ववर्चनास्मिन्न जना भवश्चे यदा तदा त्वं निशयोगशक्त्या स्ववर्षमेन द्व्यददातु वर्षम् जितेन्द्र दत्तां कमनीं जयन्तीम् अतोद्वहन्नात्मकरात्तयोः तथाशयोऽपि अजीजनस्तत्र शतं तनुजाम् येषां क्षितीशो भरतोऽग्रजन्मा नवां भवन् योगिवरा नवन्ये त्वपालयन् भारतवर्षखण्डां सैका त्वशीतिस्तव शेषपुत्राः तपोबलात् पुरस्पुरभूयमीयुः उक्त्वा सुतेभ्योत मुनीन्द्र मध्ये विरक्तिभक्त्यान्वितमुक्तिमार्गं स्वयं गताः पारमहंस्य वृत्तिम् अधा जडोन्मत्त पिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृष्णां महीमहीनात्मरसाभिलीनः शयुव्रतङ्गो मृगकाकचर्यां चिरञ्चरन्नाप्यपरं स्वरूपं दवावृताङ्गकुटकाचले त्वं तापान् मापाकुरुवात नाथ इति ऋषभयोगीश्वरचरितवर्णनं नाम विंशतितमं दशकं समाप्तम्। अथ एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासनप्रकारवर्णनं मध्योद्भवे भुवैलावृतनाम्नि वर्षे गौरीप्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानं संकर्षणात्मकमधीश्वर संश्रये त्वां भद्राश्वनामकैलावृतपूर्ववर्षे भद्रश्रमो बिरुषिभिः परिणूयमानं कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देवायशीशतनुं भवन्तं ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदं नरहरिं भगवन् भवन्तं वर्षे प्रतीचिललितात्मनिकेतुमाले लीला विशेषललितस्मितशोभनाङ्गं लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमानं तस्याः प्रियाय धृतकामतनुं भजे त्वां रम्येऽप्युयुतीषि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सलमम सुरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षे हिरण्मय समाव्यय
यातराहम् आसीनमद्रिधृतिकर्मठकामठाङ्गं संसेवते पितृगणप्रवरोद्यमायं तन्त्वां भजामि भगवन् परिचिन्मयात्मन् किंचोत्तरेषु पुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुति प्रभेद्ये द्रंष्ट्राग्रदृष्ट दुष्टघन पृष्ठ गरिष्ठवश्म त्वं पाहि विज्ञनुत यज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसकः परिपाहि भूमन् फ्लाक्षेर्करूपमहिषाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनिवं निरूपं क्रौञ्चेम्बुरूपमत वायुमयं च शाके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रराश्च पुश्चादिकेष्ववयवेष्टव विकल्प्यमान्यैः त्वं शिंशुमार वपुषा महतामुपास्यः संध्यासुरुन्दिनरकं मम सिन्धुशायिं पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीचं नीलाम्बरं द्रुतलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथा अथ जम्बूद्वीपादिषु भगवदुपासना प्रकार वर्णनं नाम एकविंशतितं दशकं समाप्तम्। अथ षष्ठमं स्कन्दं द्वाविंशतितमं दशकम् अजामिलोपाख्यानम् अजामिलो नाम महीसुरापुरा चरन् विभो धर्मपतान् गृहाश्रमी गुरोर्गिराकाननमेत्य दृष्टवान् सुदुष्टशीलान् कुलटां मदाकुलां स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममृत्यज्य तया समारमम् आधर्मकारी दशमी भवन् पुनः ददौ भवन्नाम युते सुते रतिं समृत्युकाले यमराज किंकरां भयंकरा स्त्रीन विलक्षयन् धिया पुरा मनाक्वत् स्मृतिवासना भला जुहाव नारायण नामकं सुतं दुराशयस्यापि तदात्मनिर्गतत्वदीयनामाक्षरमात्र वैभवात् पुरोभिपेतु भवदीय पार्षदाः चतुर्भुजाः पीतपटा मनोरमाः अमुञ्च सम्पश्च विकर्षतो भटान् विमुञ्चते रुदुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापन् निखिलं न्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पंडिताः न निष्कृतिं किं विदिता भवद्वशाम् इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्या विहिता व्रतादयः पुनन्ति पापन्न लुनन्ति वासनाम् अनंत सेवा तु निकृन्तति द्वयीमिति प्रभो त्वत्पुरुषा बभाषिरे अनेन भो जन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृति कृता यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणाममुद्यापि मुकुन्द कीर्तनं दहत्यगौगान् महिमास्य तादृशा यथाग्निरेन्दासि यथौ पदं गदाम् इति प्रभो त्वत्पुरुषा बभाषिरे इति ऋतैयाम्य भटैरपाश्रुते भवत्पटानां च गणे तिरोहिते भवत्कृतिं कञ्चन कालमाचरम् भवत्पदं प्रापि भवत्पटैरसौ स्वकिंकरावे धनशंकितो यमः
त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीय भृत्या न शिशिक्षं मच्चकैः सदेव वातालयनाथ पाहि माम् इति अजामिलोपाख्यानं नाम विंशतितमं दशकं समाप्तम्। अथ त्रयोविंशतितमं दशकं तक्षचरितं चित्रकेतोपाख्यानं वृत्रवधवर्णनम्। प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनव्यदितसर्गविवृद्धिकामः अविर्बभूवित तदा लसदष्टबाहुः तस्मै वरं तदिततां च वधूमसिक्नीं तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासं ऋषये सम्ममोच शापं भक्तोत्तमस्त्वपिरनुग्रहमेव मेने षष्ठा ततो दुहितृभिः सृजत कुलौघं दौहित्रसूनुरत तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजामयदिन्द्रमाजौ देवत्वदीय महिमा खलु सर्वजैत्रः प्राक्यूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिसप्रभावात् लब्धैकपुत्रमत तत्र ते सपत्नी सङ्गैरमुह्यदवशस्तव माययासौ तं नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावुदुपदर्श्य सुतस्य जीवं कस्यात्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा दर्शन विधौ नृपतिं न्ययुगत् स्तोत्रं च मन्त्रनुपि नार ततो लब्ध्वा तोषाय शेषवपुषो ननुते तपस्यं विद्याधराधिपतितां सहि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्व भजनद्भवन्तं तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः तत्त्वात्मतत्त्वमनुगृह्य तिरोदधाता त्वद्भक्तमौलिरतसोऽपि च लक्षं वर्षाणि हर्षुलमुना भुवनेषु कामं संगापयन् गुणगणं तव सुन्दरीभिः संगातिरेकरहितो ललितं चचार अत्यंत संग विगलाय भवत्प्रणुन्ना नूनं स्वरूप्य गिरिमाप्य महत् समाजे निश्चङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नु मयाभिशेषे निस्सम्भ्रमस्त्वयमयाचितशापमोक्षः रुद्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समेरे विचित्रं शत्रोऽपि भ्रममपास्य गतः पदं ते त्वत्सेवनेन दितिरिन्द्रवदोद्यतापि तान्त्रत्युतेन्द्र सुहृदो मरुतोऽभिलेमे दुष्टाशयेऽपि शुभदैव भवन्निषेव तत्तादृशस्त्वमव मां पवनालयेश इति दक्षचरितं चित्रकेतूपाख्यानं वृत्रवधवर्णनं चेति त्रयोविंशतितमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते।